ॐ नमः शिवाय। ॐ नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय शिवाय च ईशानाय मखघ्नाय नमस्ते मखघातिने कुमारगुरवे नित्यं नीलग्रीवाय वेदसे विलोहिताय धूम्राय व्याधिनेन पराजिते नित्यं नीलशिखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याताय च सुरेतसे आचिन्त्याम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषभध्वजाय मुण्डाय जटिले ब्रह्मचारिणे तप्यमानाय सलिले ब्रह्मण्याय जिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते नमो नमस्ते सत्याय भूतानां प्रभवे नमः। पञ्चवक्त्राय शर्वाय शङ्कराय शिवाय च नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रशीर्षाय सहस्रभुजमन्यवे सहस्रनेत्रपादाय नमः सङ्ख्याय कर्मणे नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्त्यानुकम्पिने नित्यं सिद्ध्यन्तानो वरप्रभो। एवं स्तुत्वा महादेव वासुदेव सहार्जुन प्रसादयामास भवं तदा मनोकामना उपलब्धये।